श्री वेदांत देशिक विरचितम् दशावतार स्तोत्रम् श्रीमान् वेंकटनाथार्यः कवितार्किक केसरी वेदांताचार्यवर्यो मे सन्निधत्ताम् सदा हृदि सन्निधत्ताम् सदा हृदि। देवो न शुभमातनोतु दशधा निर्वर्तयन् भूमिकाम् रंगे धामनि लब्ध निर्भररसैः अध्यक्षितो भावुकैः यद्भावेषु पृथक् विधेषु अनुगुणान् भावान् स्वयं बिभ्रति यद्धर्मैरिह धर्मिणी विहरते नानाकृतिर्नायिका। निर्मग्नश्रुतिजालमार्गणदशा दत्तक्षणैर्वीक्षणैः अन्तस्तन्वनिवारविन्दगहनानि औदन्वती नामपां निष्प्रत्यूह तरङ्गरिङ्घणमिथ प्रत्यूढपाथश्चठा डोलारोह सदोहलं भगवतो मात्स्यं वपु पातु नः। अव्यासुर्भुवनत्रयी मणिभृतं कण्डूयनैरत्रिणा निद्राणस्य परस्य कूर्मवपुषः निःश्वासवातोर्मयः यद्विक्षेपण संस्कृतो दधिपयः प्रेङ्खोलपर्यङ्किका नित्यारोहण निर्वृतो विहरते देवः सहैव श्रिया। गोपायेदनिशं जगन्ति कुहना पुत्री पवित्री कृतब्रह्माण्डः प्रलयोर्मिघोषगुरुभिः खोणारवैघुर्घुरैः यद्दंष्ट्राङ्कुरकोटिगाढघटना निष्कम्पनित्यस्थितिः ब्रह्मस्तम्भमसौदसौ भगवती मुस्तेव विश्वंभरा। प्रत्यादिष्टपुरातनप्रहरणग्रामः क्षणं पाणिजैः अव्यात्रीणि जगन्त्यकुण्ठमहिमा वैकुण्ठकण्ठीरवः यत्प्रादुर्भवनादवन्ध्यजठरा यादृच्छिकाद्वेधसां या काचित् सहसा महासुरगृहस्थूणा पितामह्यभूत् व्रीडा विद्वदान्यदानवयशो नासीरघाटी भटः
त्रैयक्षम्मकुटं पुनन्नवतु नस्त्रै विक्रमो विक्रमः यत्प्रस्तावसमुच्छितध्वजपटीवृत्तान्तसिद्धान्तिभिः श्रोतोभिः सुरसिन्धुरष्टसु दिशासौधेषु दोधूयते। क्रोधाग्निं जमदग्निपीडनभवं संतर्पयिष्यन् क्रमादक्षत्रामिह संततक्षययिमां त्रिसप्तकृत्वक्षितिं दत्त्वा कर्मणि दक्षिणां क्वचन तामास्कन्ध्य सिन्धुं वसन् अब्रह्मण्यमपाकरोतु भगवान् अब्रह्मकीटं मुनिः पारावारपयो विशोषणकलापारीण कालानलज्वालाजालविहारहारिविशिख व्यापारघोरक्रमः सर्वावस्थसकृत्प्रपन्नजनता संरक्षणैकव्रती धर्मो विग्रहवान् अधर्मविरतिं धन्वी स तन्वेतनः भगत्कौरवपट्टणप्रभृतयः प्रास्तप्रलम्बादयः तालाङ्कस्य तथाविधा विहृतयस्तन्वन्तु भद्राणि नः क्षीरं शर्करयेव याभिरपृथग्भूताः प्रभूतैर्गुणैराकौमारकमस्वदन्तजगते कृष्णस्य ताः केलयः नाथायैव नमः पदं भवतु नश्चित्रैश्चरित्रक्रमैः भूयोभिर्भुवनान्यमूनिकुहना गोपाय गोपाय ते कालिन्दीरसिकाय कालियफणिस्फारस्फटावाटिका रङ्गोत्सङ्गविशङ्कचङ्क्रमधुरा पर्याय चर्याय ते भाविन्या दशया भवन्निह भवध्वंसाय नः कल्पताम् कल्की विष्णुयशस्सुतः कलिकथाकालुष्यकूलङ्कषः निःशेषक्षतकण्टके क्षितितले धाराजलौघैर्ध्रुवम् धर्मं कार्तयुगं प्ररोहयति यन्निस्त्रिंशधाराधरः इच्छामि न विहारकच्छप महापुत्रीं यदृच्छाहरे रक्षावामनरोषराम करुणा काकुत्स्थहेलाहलिन् क्रीडावल्लव कल्कवाहनदशा कल्किन्निति प्रत्यहम् जल्पन्तः पुरुषाः पुनन्ति भुवनं पुण्यौघपण्यापणाः विद्योदन्वति वेङ्कटेश्वरकवौ
जातं जगन्मंगलं देवेशस्य दशावतार विषयं स्तोत्रं विवक्षेतयः वक्त्रे तस्य सरस्वती बहुमुखी भक्तिः परा मानसे शुद्धिः कापितनो दिशासु दशसु ख्याति शुभा जृंभते। कवितार्किक सिंहाय कल्याण गुणशालिने श्रीमते वेंकटेशाय वेदांत गुरवे नमः। कवितार्किक सिंहाय कल्याण गुणशालिने श्रीमते वेंकटेशाय वेदांत गुरवे नमः।